हर हर महादेव। ऋग्वेद शाकल शाखा श्रृंगेरी पद्धति अवमान पाठ। श्री गुरुभ्यो नमः। हरि ओम। स्वादिष्ठया मदिष्ठया पवस्व सोमधारया इंद्राय पातवे सुतः रक्षोहा विश्वचर्षणिरभियो निमयो हतम् द्रोणासधस्थमा सतत वरिबोधातमो भवमं हिष्ठो वित्रहन्तमः परशिराधो मघोनाम् अभ्यर्षमहानान् देवानां वीतिमन्धसा अभिवाचमुतश्रवाः त्वामुच्छाचरामसि तदिदर्थं दिवे दिवे इन्दो त्वेन आशसाः पुनातिते परिश्रुतं सोमं सूर्यस्य दुहिता वारेण शश्वतातना तमेमन्वे समर्या गृह्णन्ति योषणो दशा स्वसारः पार्ये दिवे तमीं हिन्वन्त्यग्रबोधमन्ति बाकुरन्धृतिं त्रिधातुवारणं मधु अभे ममघ्न्या उत श्रीणन्ति धेनवशुषुं सोममिन्द्राय पातवे अस्येदिन्द्रो मदेश्वा विश्वाभित्राणि जिघ्नते शूरो मघा च मह्मते पवस्वदेव वीरति पवित्रं सोमरंक्ष्या इन्द्रमिन्दो वृषा विशा आवच्छस्वमहिप्सरो विषेन्दोद्युम्नवत्तमः आयोनिन्धर्णसिः सदः अधुक्षत प्रियं मधुधारा सुतस्य वेधसाः अपोवसिष्ठसुक्रतोः महान्तं त्वामहीरन्वापो अर्षन्ति सन्धवः यद्गोभिर्वासगिष्यसे समुद्रो अप्सु मामृजे विष्टम्भो धरुणो दिवः सोमः पवित्रे अस्मयोः अचक्रदद्वृषा हरिर्महान् मित्रो न दर्शतः संसूर्येण रोचते गिरस्त इन्द ओजसा मर्मृज्यन्ते अपस्युवाः याभिर्मदाय शुम्भसे तन्त्वा मदाय घृष्वग उलोककृत्नुमीमहे तव प्रशस्तयो महीः अस्मभ्यमिन्दविन्द्रयुर्मध्वः पवस्वधारया पर्जन्यो वृष्टिमा इव गोषा इन्दो नृषा अस्य श्वसा वाजसा उता आत्मा यज्ञस्य पूर्व्यः एष देवो अमर्त्यः पर्णवेरिवदीयते अभिद्रोणान्यासदम् एष देवो विपाकृतो दिह्वरांसि धावते पवमानो अदाभ्यः एष देवो विपन्युभिः पवमानऋतायुभिः हरिर्वाजाय मृज्यते एष विश्वानिवार्याशूरो यन्निवसत्वभिः पवमानस्य शासते एष देवो रथर्यति पवमानो दशस्यते आविष्कृणोति वग्वनुम् एष विप्रैरभिष्टितोपो देवो विगाहते दधद्रत्नानि दाशुषे एष दिवं विधावति तिरोरजांसि धारया पवमानः कनिक्रदत् एष दिवं व्यासरत्तिरोरजांसि स्मृतः पवमानस्वध्वरः एष प्रत्नेन जन्मना देवो देवेभ्यः सुतः हरिः पवित्रे अर्षते एष उस्य पुरुव्रतो जज्ञानो जनयन्निशाः धारया पवते सुतः सना च सोमजेषि च पवमानमहिश्रवाः अथानो वस्य संस्कृधे सना ज्योतिस्सना स्वा अर्विश्वा च सोमसौभगा अथानो वस्य संस्कृधे सना दक्षमुतक्रतुमवसोममृधो जहे अथानो वस्य संस्कृधे पवेतारः पुनीतन सोममिन्द्राय पातवे अथानो वस्य संस्कृधे त्वं सूर्येण आभजत वक्रत्वातभोतिभिः
अथानो वस्य संस्कृते तव कृत्वा तवोतिभिर्जोक्पश्येम सूर्यम् अथानो वस्य संस्कृते अभ्यर्षस्वायुधसोमद्विबर्हसं रयिम् अथानो वस्य संस्कृते अभ्या अर्षानपच्युतो रयिं समत्सु सासहिः अथानो वस्य संस्कृते त्वां यज्ञैरवे वृधन् पवमानविधर्मणि अथानो वस्य संस्कृते रयन्नश्चित्रमश्विनमिन्दो विश्वायुमाभरा अथानो वस्य संस्कृते समिद्धो विश्वतस्पतिः हरिः ओम्।